व्याख्या मुद्रां करसरसिजै पुस्तकं शंखचक्रे बिभ्रद्भिन्न स्फटिकरुचिरे पुण्डरीके निषण्ण अम्लानश्रीरमृतविशदैरंशगत्प्लावयन्माम् आविर्भूयात् मानसे वागधीशः। कृष्णाय वासुदेवाय हरे परमात्मने प्रणतक्लेशनाशाय गोविंदाय नमो नमः। संस्कृत शौर्यम् इति आमुखपटले सम्बद्धाः समेऽपि विद्वांसः समेऽपि जिज्ञासवः छात्राः सहृदयाः सज्जनाः एतस्य संस्कृतशौर्यमिति आमुखपटलस्य संस्थापकः प्रबन्धकश्च डॉक्टर राजकुमारः समेषां स्वागतं वर्तते एतस्मिन् महाभाष्यव्याख्याने। अधुना विप्रतिषेधे परं कार्यम् इति सूत्रस्य व्याख्यानं प्रचलति। पूर्वदिने एतत् वार्तिकं यद् वर्तते तस्य विषये व्याख्यानमासीत्, किन्तु सम्यक्तया तस्य व्याख्यानं नाभवत्। अतः अद्य तस्मादेव तत्र पाठः प्रारभ्यते। वार्तिकमस्ति एङ् णि इण् ङि शी नामात् गुणः सवर्णदीर्घत्वात्, अर्थात इण् ङि शी एतेषां विषये आद्गुण इति सूत्रेण गुणस्य प्राप्तिर्भवति, अकसवर्णदीर्घ इति सूत्रेण दीर्घस्य प्राप्तिर्भवति इति एतस्य तात्पर्यम्। एतस्मिन् विषये विचारणीयमिदमस्ति यत् साधुत्व विचार विषये तत्र पक्षद्वयं स्वीक्रियते भगवता भाष्यकारेण। एकः पदसंस्कार पक्षः, अपरश्च वाक्यसंस्कार पक्षः। पदसंस्कार पक्षे केवलं पदस्यैव साधुत्वं क्रियते। यथा रामः इति पदं, रामम् इति पदं, रामौ इति पदम्, एवं रूपेण यानि यानि एतानि पदानि सन्ति तेषां पृथक् पृथक्तया साधनं क्रियते। एवं भवति भवता भवन्ति, यजति यजताः यजन्ति, यजते यजेते यजन्ते इत्यादि तत्र तिङन्तपदानामपि तादृशी व्यवस्था वर्तते। कदाचित् वाक्यपक्षः अपि स्वीक्रियते। वाक्यपक्षे किं भवति, तत्र सुबन्तपदानां तिङन्तपदानां सहैव तत्र तेषां वाक्यघटकानाम् अन्वाख्यानं क्रियते। तदेव तत् वाक्यान्वाख्यानपक्षः वर्तते। अत्र वाक्यान्वाख्यानपक्षस्य आश्रयणं वर्तते तस्मिन् कार्ये। अतएव एतत् स्वरूपमस्ति इण् ङि शीनाम् आद्गुणः सवर्णदीर्घत्वात्। यतोहि अत्र इण् ङि शीनाम् अत्र इण् ङि इति वर्तते। अत्र इण्यनेन इट् इत्यस्य ग्रहणं वर्तते। ता आताभ्या थास् आथां त्वम् इड् वहि महि। अदेव अत्र इड् इति स्वरूपं वर्तते प्रत्ययस्य। अत्र जरणास्क्युनास्को इति सूत्रेण अनुनासिके सति प्रकारस्य स्थाने अत्र इण् ङि इति रूपम् अत्र निष्पद्यते। तत्र इट् इति प्रत्ययः, ङि इति प्रत्ययः, शी इति आदेशरूपः प्रत्ययः। शी इति तत्र नपुंसकाच्च इति सूत्रेण औ इत्यस्य स्थाने शी इति आदेशः भवति। तादृशं स्वरूपम् अत्र वर्तते। अत्र इण् ङि शीनाम् आद्गुणः सवर्णदीर्घत्वात् प्रयोजनम् इति भगवता भाष्यकारेण व्याख्यातं। तत्र प्रयोगाः दर्शिताः सन्ति। अयज इन्द्रम्, अवप इन्द्रम्, वृक्ष इन्द्रम्, रक्ष इन्द्रम्, त इन्द्रम्, य इन्द्रम्, एतानि उदाहरणानि सन्ति। तत्र स्वरूपं किं भवति, यथात्र यज धातुः भवति, इंद्र शब्दः वर्तते।
अत्र वाक्य संस्कार पक्षे यद् धातोः अत्र लङ्लकारः अडागमः तं पुरुष एकत्व विवक्षायाम् एकवचनमत्र इट् इति प्रभवति। एव इंद्र शब्दात् प्रातिपदिक संज्ञायां जातायां तत्र द्वितीया विवक्षायाम् अत्र द्वितीया विभक्ति तत्रापि एकवचने अम् इति प्रत्ययः भवति। तेन अयज इत्यवस्थायां कर्तरिशब्देन शब्द सृति अयज अ इ इंद्र अम् इति अवस्था भवति। एवमेव वप बीज संतापने इति धातुः वर्तते। तत्रापि अत्र यदा आत्मनेपदस्य विवक्षा भवति लङ्लकारे तं पुरुषैकवचने इडागमे इडागमन अने तत्र इट् प्रत्यये अत्र पूर्वम् अडागमे अवप इ शपि सति अवप अ इ एवं इंद्र शब्दादपि अत्र द्वितीयैकवचने अम् प्रत्यये अवप अ इ इंद्रम इंद्र अम् इत्यादि तत्रापि एव अवस्था भवति। अत्र किं भवति अयज अ इ इंद्रम अवप आ इ इंद्रम इत्यस्थलद्वये अत्र अकाशवर्णे दीर्घ इत्यस्य दीर्घस्यापि इ इंद्रम इति विषये वर्तते प्राप्ति अकाशवर्णे दीर्घस्य। आ इ इत्यवस्थायां अयज अ इ अवप अ इ अत्र आद्ग्राहित सूत्रेण गुणस्य प्राप्तिर्वर्तते। अत्र भाष्यकारः कथयति परत्वात् सवर्णदीर्घस्य प्राप्तिरस्ति अस्य यतो हि परं सवर्णदीर्घ इति सूत्रं वर्तते अतः तस्य प्राप्तिः भवति। किन्तु अन्तर्भूतनिमित्तकत्वम् अन्तरङ्गत्वम् इति रीत्या अयज अ इ इति अवप अ इ इत्यत्र आ इ इत्यत्र गुणः अन्तर्भूतकत्वात् अन्तर्भूतनिमित्तकत्वात् अन्तरङ्गः वर्तते इति कृत्वा तत्र आद्गुणः इत्यनेन गुणः भवति। तेन अयजे इन्द्रम् अवपे इन्द्रम् इत्यवस्थायाम् अत्र अयादेशे यकारस्य च तत्र लोपः शाकल्यस्य सूत्रेण लोपे सति अयज इन्द्रम् अवप इन्द्रम् इति स्वरूपं निष्पद्यते। एवमेव वृक्षशब्दः अत्र वृक्षे इन्द्रं प्लक्षे इन्द्रम् इति रूपं वर्तते। अत्र वृक्षशब्दात् प्लक्षशब्दात् सप्तम्येकवचने तत्र ङि प्रत्ययः भवति। अत्रापि वाक्यसंस्कारपक्षः एव वृक्षे इन्द्रं यजते एवं रूपेण किमपि वाक्यं भवेत्। वृक्षे इन्द्रं यजते प्लक्षे इन्द्रं यजते। तो एतस्मिन् वाक्ये वृक्षे इन्द्रं प्लक्षे इन्द्रम् इत्यत्र वृक्षशब्दात् प्लक्षशब्दात् सप्तम्येकवचने ङि विभक्तिर्भवति। तेन वृक्ष इ इन्द्रं या इन्द्र अम् इति वक्तुं शक्यते। प्लक्ष इ इन्द्र अम् अत्रापि तथैव वृक्ष इ प्लक्ष इ इत्यत्र आद्गुणः इत्यनेन गुणस्य प्राप्तिः। इ इन्द्र अम् इत्यत्र आकाशवर्णे दीर्घ इति सूत्रेण दीर्घस्य प्राप्तिः। कस्य विधानं पूर्वं भवेत् कृत्वा परत्वात् तत्र सवर्णदीर्घस्य प्राप्तिर्भवति। किन्तु अयं गुणः अन्तरङ्गः वर्तते इति कृत्वा अत्रापि आद्गुणः इति सूत्रेण गुणः भवति। तेन
वृक्षे इंद्रम यजते प्लक्षे इंद्रम यजते इति स्वरूपं जायते। अत्रापि तथैव एच एव इति सूत्रेण अयादेशे यकारस्य विकल्पेन लोपः शाकलस्य सूत्रेण लोपे सति वृक्ष इंद्रम प्लक्ष इंद्रम इति रूपं जायते। एवमेव त इंद्रम य इंद्रम इति स्वरूपं अत्र त इति शब्दः तत्ते तानि विषयकः वर्तते, यत् ये यानि इति विषयकः वर्तते। अत्र तत् शब्दात् अथवा अत्र स्त्रीलिंगात् शब्दात्, स्त्रीलिंगात् तत् शब्दात् यत् शब्दादपि तत्रापि ते इति ये इति रूपं भवतः। यतो हि तत्रापि तत् शब्दात् यदा स्त्रीलिंगे यदा तत्र ते बालिके इंद्रम यजेते, ये बालिके इंद्रम यजेते एवं रूपेण, यतो यज धातु देव पूजा संगति करणे तो इंद्रम देवं पूजयतः अर्चतः इति विवक्षायाम् अत्र यदा तत् शब्दात् यत् शब्दात् यदा नाम तत्र औ इति प्रत्यये यदा अतो गुणे पर रूपे टापि सति ता इन त औ या औ इत्यवस्थायाम् औंग आपै सूत्रेण औंग शी भावे तत्र ता ई या ई इति अवस्था भवति। एवं इंद्र अम इति अवस्था भवति। अस्याम् अवस्थायामपि आदिगुण इति सूत्रेण गुणस्य प्राप्ति अथ च अकाशवर्णे दीर्घ इति सूत्रेण दीर्घस्य प्राप्ति। यदा तत् शब्दः यत् शब्दः नपुंसक लिंगः स्वीक्रियते तदा तत् शब्दात् अपि नपुंसक विवक्षायां यदा तत् शब्दात् यत् शब्दात् अविभक्तिर्भवति तदादिनाम इति सूत्रेण अत्वे तत्र अतो गणितरूपे च कृते सति ता औ या औ इत्यवस्थायां नपुंसकाच्च इति सूत्रेण शी इति आदेशे त ई इंद्र अम य ई इंद्र अम एवं रूपेण अवस्था भवति। अत्रापि आदिगुण इति सूत्रेण गुणस्य प्राप्तिः वर्तते। अथ च आकाशवर्णे दीर्घ इति सूत्रेण दीर्घस्य प्राप्तिः भवति। फलतः अत्र किं जायते, अत्र आदिगुणः इत्यनेन गुणः भवति, अनन्तरम् एचो एव यावः इत्यनेन अयादेशे वयत्र लोपः शाकलस्मिन् पाक्षिके यकारस्य लोपे कृते सति अत्रापि तो इंद्रम य इंद्रम इति रूपं निष्पद्यते। एवं अत्र तादृशः दोषः दत्तः यस्य समाधानं कृतम् आदिगुणः इति गुणस्य प्राप्नोति सवर्णदीर्घत्वं च परत्वात् सवर्णदीर्घत्वं स्यात्। आदिगुणः तत्र अन्तरङ्गतः भवति यतो हि परतः अन्तरङ्गं बलवत् इति समाधानम् अत्र भवता भाष्यकारेण अत्र दत्तम्। वार्तिककार अत्र किमपि तत्र भिन्नमेव स्वकीयमतम् अत्र प्रस्तौति। नवा सवर्णदीर्घत्वस्य अनवकाशत्वात् तत्र भवता यत् प्रतिपादितम् एतेषु स्थलेषु अयज इंद्रम अवप इंद्रम रक्ष इंद्रम रक्ष इंद्रम तो इंद्रम य इंद्रम इत्यत्र यद् भवता कथितं
परत्वात् सवर्ण दीर्घत्वं प्राप्नोति आद्गुणः भवति अंतरंगतः अर्थात अंतरंगत्वात् सवर्ण दीर्घत्वं प्रवाद्य आद्गुणः इति सूत्रेण गुणः भवति इति भवतः कथनं वर्तते। किन्तु सवर्ण दीर्घः यद्यपि आद्गुणः अंतरंगः वर्तते तदापि अत्र सवर्ण दीर्घः यः यत् वर्तते तत् अपवादः भवति। कथं भवति अपवादः? पश्यतु तावत् यत्र अकः अवर्णस्य स्थितिर्भवति सर्वत्र आद्गुणः इत्यनेन गुणस्य प्राप्तिः। अवर्णादच् परे पूर्वपरयो गुण एक आदेशस्य यथा दैत्य धन अरिः। एवं सर्वत्र यत्र कुत्रापि अकः सवर्णः अकारः परे भवति तत्र आद्गुणः इति गुणस्य प्राप्तिर्वर्तते अकः सवर्णी इति दीर्घस्य प्राप्तिर्वर्तते। एवमेव यदा यथा उपधन इन्द्रः एवं उमाधन ईशः सूर्यधन ईशः इत्यादि सर्वेषु स्थलेषु तत्र आद्गुणः इत्यस्य गुणस्य प्राप्तिर्वर्तते। नहीं तत्र गुणः तत्र तु भवत्येव। यथा श्रीधन ईशः विष्णुधन उदयः अत्र सर्वत्र इकोयणि सूत्रेण यणः प्राप्तिर्वर्तते। एवं निरवकाशः भवति अकसवर्णे दीर्घ इति सूत्रो सः निरवकाशः स निरवकाशो विधिर्वादः तर्हि वादत्वात् स्वपक्षे आद्गुणः इति सूत्रम् एवमेव तत्र इको यणति सूत्रं बाधते सामान्य बाधपक्ष नियमेन। अतएव अत्र कैयटः प्रतिपादयति दण्डाग्रम इत्यत्र आद्गुणः इति प्राप्नोति कुमारी इत्यत्र यणादेशः प्राप्नोति सवर्ण दीर्घः सर्वथा अत्र भवति तत्र निरवकाशः। तो निरवकाशः विधि अपवादः भवति अपवादत्वात् सर्वं विधिं बाधते। तत्र आकाशवर्णे दीर्घ इति अपवाद विधि आद्गुणः इति सूत्रमपि बाधेत अथ च युको यणच् इति सूत्रमपि बाधेत। फलतः अत्रापि आद्गुणः इति सूत्रस्य अपवादत्वात् प्रबाधकं भवति अकसवर्णे दीर्घ इति सूत्रं तेन सवर्ण दीर्घ अत्र स्यात्। फलतः अयजे इन्द्रम् अवपे इन्द्रं वृक्षे इन्द्रं प्लक्षे इन्द्रं ते इन्द्रं ये इन्द्रम् इत्यादि ये प्रयोगाः अत्र साधिताः सन्ति तेषां केषामपि अत्र सिद्धिर्न भवितुमर्हेत् इति प्रश्नः। इति विषये अत्र भाष्यकारः किं प्रतिपादयति? भाष्यकारः कथयति नैतत् अन्तरङ्गेऽस्ति अनवकाशं परम्। तात्पर्यं किं वर्तते? अपवादस्य मुख्यं बलं भवति निरवकाशत्वम्। यदा स एव विधिः कुत्रापि सावकाशः भवति तर्हि तस्य निरवकाशत्वं सामर्थ्यं हीयते। फलतः अन्यत्र सह विधि अबाधत्वात् न कमपि विधिं बाधयितुम् अर्हति। तात्पर्यम् अत्र किमस्ति? यतोहि एक निमित्त प्राप्त विध्यंतर बाधनेन सावकाशः सवर्ण दीर्घः अंतरंगं बाधितुं न शक्नोति इति भावः इति कथनं कैयटस्य वर्तते। अत्र एक निमित्त प्राप्त विध्यंतर बाधनेन अर्थात दंडधन अग्रम कुमारी धन ईहते इत्यादि स्थलेषु अत्र अबाधत्वेन आद्गुणं प्रबाध्य दंड अग्रम इत्यादिषु स्थलेषु सवर्ण दीर्घः चरितार्थः एवं कुमारी ईहते इत्यत्रापि चरितार्थः। फलतः
यदा सह विधि चरितार्थः तत्र तत्र तस्य अनवकाशत्व रूपम यत् सामर्थ्यम तत् संपन्नम पुनः अन्यत्र स्थले सामान्यवाद पक्षत्वेन सर्वत्र सह सर्वेषु उदाहरणेषु विषये तत्र बाधकं तत्सूत्रं सक्षमं न भवेत्। अतएव कथयति कैयटः एक निमित्त प्राप्त विध्यंतर बाधनेन सावकाशः। एक निमित्तं नाम तत्र दंडाग्रम इत्यादि चरितार्थं वर्तते एतत् सूत्रम्। एवमेव तत्र कुमारी ईहते इत्यादि श्लेष चरितार्थम्। फलतः अत्र अयज इ इंद्रम अवप इ इंद्रम वृक्ष इ इंद्रम प्लक्ष इ इंद्रम त इ इंद्रम य इ इंद्रम इत्यादि स्थलेषु यत् आदिगुणस्य सवर्ण दीर्घयोः प्राप्तिः वर्तते तत्र सवर्ण दीर्घः आदिगुणः इति सूत्रम् अनवकाशत्वात् अबाधत्वेन बाधकं न भवितुमर्हति अन्यत्र चरितार्थत्वात्। अतएव परिभाषा वर्तते अपबाधः यद्यन्यत्र चरितार्थः तर्हि उत्सर्गेण बाधते। तत्र अबाधशास्त्रं सवर्णदीर्घशास्त्रम् उत्सर्गशास्त्रम् आदिगुणः इति शास्त्रम्। फलतः अत्र अन्तरङ्गस्य आदिगुणः इत्यस्य बाधकः सवर्णदीर्घ इति सूत्रं न भवितुमर्हति। अतः अत्र पूर्वसवर्णदीर्घस्य सदीर्घं प्रवाद्य तत्र आदिगुणः सूत्रेण गुणः एव भवति। तेन अयज इंद्रम अवप इंद्रम प्रक्ष इंद्रम प्लक्ष इंद्रम त इंद्रम य इंद्रम इत्यादि ये प्रयोगाः ते सम्यक्तया सिद्ध्यन्ति इत्येव तात्पर्यं वर्तते। अतएव अत्र नागेशभट्टः तत्र कैयटः प्रतिपादयति स्वकीये। सः कथयति यथा गोत्रे अलुक अच इति अलुका लुक बाध्यते। अत्र अलुका लुक बाध्यते अतः अत्र लुक न भवति गोत्रे अलुक इत्यत्र। एवं अतएव अत्र लिखितं नवापरत्वादिति प्रतीके कैयटेन यथा तत्र परत्वेन न व्यवस्था अपितु अन्तरङ्गत्वेन तथा आद्गुणोऽपि समानकक्षः दीर्घेण बाध्यते न तु अन्तरङ्गः दीर्घेण बाध्यते। एवं अत्र विचारितः वर्तते। अग्रे विचारः वर्तते ऊङ्गापोरेकदेशः इत्त्वलोपाभ्याम्। अत्रापि एतत् उदाहरणं वर्तते। ऊङ् आप ऊङ्गापोः एकादेशः इत्त्वलोपाभ्याम् इति वार्तिकं वर्तते। ऊङ्गापोः एकादेशः इत्त्वलोपाभ्यां भवति अन्तरङ्गतः। तो ऊङ्गापोः एकादेशः ऊङ् इत्यस्य एकादेशः एवं आप इत्यस्य यः एकादेशः सः इत्त्वलोपाभ्याम् अन्तरङ्गतः भवति। अत्र प्रयोजनम् इत्त्वात् एकादेशः खट्टुयति मामीयति इति प्रयोगः अत्र वर्तते। अत्र किमस्ति खट् शब्दः तत्र स्त्रीत्वविवक्षाम् अत्र टाप् भवति। तेन खट्वा इति रूपं भवति। एवमेव माल इति शब्दः अत्रापि तत्र स्त्रीत्वविवक्षाम् अत्र आपि सति माला इति रूपं भवति। आत्मानं खट्वाम् इच्छति
आत्मानं मालाम् इच्छति इति विग्रहे अत्र सुपात्मना क्यच इति सूत्रेण क्यच प्रत्ययो भवति। खट्वा क्यच माला क्यच इति भवति। क्यच इत्यत्र ककारस्य चकारस्य लोपे क्यप् इति पकारस्य च घटकः यः चकारः क्य क ककारः तस्य लोपो भवति। तेन मालाय खट्वाय मालाय इति भवति। अस्याम् अवस्थायां क्यचित् सूत्रेण इत्वे सति अत्र खट्वा इ य अत्र इत्यस्य प्राप्तिर्वर्तते। इत्थं तु पूर्वपश्चात् भवति, इत्यस्य प्राप्तिर्भवति। एवमेव अन्यत्र अत्र खट्व आ इत्यत्र माल आ इत्यत्र अकाशवर्णे दीर्घ इति सूत्रेण दीर्घस्य प्राप्तिर्भवति। एवमेव इत्वस्य प्राप्तिर्भवति। अत्र यदा अस्माभिः उक्तं सूत्रं वर्तते तत्र नामधातु प्रकरणे आगतमस्ति। सूत्रं वर्तते क्यचिच इति सूत्रम् अस्य ई स्यात् क्यचि परि इति सूत्रार्थः। अत्र क्यचि सूत्रेण इत्वस्य प्राप्तिः वर्तते। एवं अत्र लोपस्यापि प्राप्तिर्वर्तते। तत्र किं पूर्वं स्यात्? इत्वं वा स्यात्, सवर्ण दीर्घो वा स्यात्? तत्र प्रश्नः भवति चेत् अत्र इत्वं न भवेत्, पूर्वं सवर्ण दीर्घः स्यात् तर्हि किं भवेत्? अथवा पूर्वं तत्र इत्वमेव स्यात् तर्हि का हानि इति प्रश्नः भवति। यतोहि स्वरूपं किं वर्तते? खट्वा खट्व आ य इति तत्र स्वरूपं भवति। यत्रापि चेत् पदसंस्कार वाक्यसंस्कारपक्षः एव आश्रियते तथा। खट्वीयति देवदत्तः, मालीयति देवदत्तः इति सम्पूर्णं वाक्यं वर्तते। तर्हि खट्वशब्दः मालशब्दः, तस्मात् टाप् प्रत्ययः खट्व आ माल अ इति वर्तते। अत्र क्यच इति सूत्र नारायण तत्र सुपात्मना क्यच इति सूत्रेण अत्र क्यच प्रत्ययः, तत्रापि अनुबन्धलोपे सति खट्व आ य माल अ य एवं रूपेण अत्र स्वरूपं वर्तते। एतस्मिन् पक्षे अत्र इत्वस्य प्राप्तिः वर्तते। एवमेव सवर्णदीर्घस्य प्राप्तिर्वर्तते। किं च स्यात् अत्र इति प्रश्नः। अतएव अत्र उक्तं वर्तते इत्वं च प्राप्नोति एकादेशस्य। इत्वस्यापि प्राप्तिर्वर्तते। अथ च तत्र सवर्णदीर्घस्य प्राप्तिः वर्तते। किं च भवेत्? अत्र भाष्यकारः कथयति परत्वात् ईत्वम्। ईत्वं परं वर्तते, परत्वात् ईत्वं भवति। तर्हि ईत्वं चेत् स्यात् तर्हि किं स्यात्? तदपि तत्र ज्ञातव्यम्। तो ईत्वं कस्य भवति? तत्र टाप् घटकस्य आकारस्य ईत्वं स्यात्। तर्हि खट् ई य माल ई य इति रूपं स्यात्। अधुना अत्र भवसंज्ञायां जातायाम् अत्र खट् घटकस्य अकारस्य माल घटकस्य अकारस्य अत्र किं स्यात्? लोपः स्यात् इति चेत् सूत्रेण। तेन किं रूपं भवेत्? अत्रापि तत्र खट्वीयति मालीयति इति रूपं स्यात्, न कश्चन दोषः।
अतः इत्थं कथं भवितुमर्हति। उच्यते एकादेशो भवति अन्तरङ्गतः। एकादेशः अन्तरङ्गः वर्तते, कथम् अन्तरङ्गः अन्तर्भूतनिमित्तकत्वात्। अतः अत्र पूर्वं सवर्णदीर्घरूपः एकादेशः अत्र भवति, तेन खट्वा य माला य इति भवति। अनन्तरं क्यचिच इति सूत्रेण ईत्वे सति मालाघटकस्य यः आकारः, खट्वा घटकस्य यः आकारः, तस्य ईत्वे कृते सति खट्वीयति मालीयत इति भवति। अतः न कश्चन दोषः भवति। अत्र प्रश्नः स्यात्, अत्र खट् अय इत्यवस्थायां पूर्वविद्यताद्गुणः इति अत्र आकारस्य ईत्वे यसेति इत्यत्र लोपः स्यात्। पूर्वविधौ अत्र किम् एवं तत्र प्रश्नः भवति। नागेशभट्टः अत्र कथयति यत् अत्र सुप्तं कथं स्यात् तर्हि उच्यते लिङ्गविशिष्टपरिभाषया प्रातिपदिकत्वारोपं विधाय अत्र सुत्पत्ति भवितुमर्हति। किल खट्वाम् आत्मानं खट्वाम् इच्छति इति रूपेण तत्र विग्रहः भवति। खट्वा अम य माला अम य इत्यवस्थायां प्रातिपदिकत्वात् तत्र नहीं तत्र अत्र तु प्रातिपदिकत्वम् एतस्मिन् धातुसंज्ञायां जातायां सुबधातु प्रातिपदिकेन तत्र भवति। अत्र सुत्पत्तिः तर्हि तत् आदाय एव तत्र खट्वां मालाम् इति भवति। खट्वां मालाम् इत्यत्र यद्रूपं तत्र लिङ्गविशिष्टपरिभाषा तस्मिन् तत्र प्रातिपदिकत्वम् आरोप्य तथा तत्र खट्वां मालाम् इति रूपं भवितुमर्हति इति सर्वः विचारः अत्र सम्पन्नः भवति एवं रूपेण। एवमेव अत्र द्वितीयं स्वरूपं तत्र दर्श्यते। लोपादेकादेशः कामण्डलेयः भद्रबाहेयः इति अत्र स्वरूपं वर्तते। तत्र किमस्ति, कमण्डलुशब्दः भद्रबाहुशब्दः अत्र वर्तते। कमण्डलुशब्दः यः वर्तते तत्रापि ऊङ् भवति। एवमेव तत्र बाहुशब्दः यः वर्तते तस्मादपि ऊङ् भवति। अनन्तरं तत्र ढक् प्रत्यये सति अत्र तत्र कमण्डलु ढक् भद्रबाहु ढक् इति रूपं जायते। अत्रापि वाक्यसंस्कार पक्षे कमण्डलु उ ढक् भद्रबाहु उ ढक् इत्येवं स्वरूपं वर्तते। अत्र ढक् इत्य ककारस्य लोपे तत्र तत्र फढकाचगां आयनेन या फढकाचगां प्रत्ययादीनाम् इति सूत्रेण अत्र ढकारस्य ए आदेशे कमण्डलु उ एय एवमेव भद्रबाहु उ एय इति अवस्था वर्तते। अत्र किम् वर्तते, कमण्डलु अत्र यः कमण्डलु यः उकारः वर्तते, अथ च तत्र भद्रबाहु घटकः यः उकारः वर्तते तस्य लोपस्यापि प्राप्तिः अत्र वर्तते। एवं एकादेशस्यापि प्राप्तिः वर्तते। अत्र किं स्यात् इत्येव प्रश्नः जायते। अत्र लोपो वा स्यात् पूर्वम् अथवा अत्र सवर्णदीर्घः स्यात्, किम् अत्र भवितुमर्हेत् इति प्रश्नः जायते। अत्र एवम् अत्र प्रश्नः जायते, किञ्च अत्र स्यात्। यतोहि अत्र किं भवति, अत्र यदा अत्र एतत् सूत्रं प्रवर्तते
अत्र कामण्डलेयः अत्र भाद्रबाहे अत्र भद्रबाहु शब्द इत्युक्ते ढक् प्रत्ययः इत्येतेन अधिवृद्धिः भवति। अत्र ऊकारस्य लोपः भवति। अनन्तरं तत्र वर्णसम्मेलने कामण्डलेयः भाद्रबाहेयः वर्तते। अत्र ऊङ् इति वर्तते। अत्र लोपः पूर्वं स्यात्, लोपात् एकादेशः अत्र भवति। अत्र एकादेशस्य प्राप्तिर्भवति। यतो हि अत्र किं स्यात्, अत्र कमण्डलु ऊ ए इति वर्तते। एवं भद्रबाहु ऊ ए इति वर्तते। अत्र पूर्वं सवर्णदीर्घः स्यात्, अनन्तरं लोपः स्यात्, तदा कामण्डलेयः भाद्रबाहेयः इति रूपं स्यात्। चेत् पूर्वम् अत्र लोपः स्यात्, फलतः तत्र और गुणः इति गुणिष्यति। अत्र कामण्डलावेयः तत्र भद्रबाहवेयः इति रूपं स्यात्। यतो हि और गुण इति गुणिष्यते उकारस्य अवादेशे, तत्र ओद् इत्यत्र ओकारस्य अवादेशे कामण्डलवेयः भद्रबाहवेयः इति रूपं स्यात्। यदा पूर्वं तत्र एकादेशः भवति, पश्चात् लोपः भवति, तर्हि दोषः अत्र न भवति। एवमेव अत्र स्वरूपं वर्तते। अतः भाष्यकारः कहते लोपादेकादेशः कामण्डलेयः भाद्रबाहे लोपस्य प्राप्नोति एकादेशस्य परत्वात् लोपः स्यात् एकादेशो भवति अन्तरङ्गतः। अतः अन्तरङ्गत्वात्, यतो हि अन्तर्भूतनिमित्तकत्वम् अन्तरङ्गत्वम् कामण्डलु उ ए भाद्रबाहु उ ए इत्यवस्थायां यदा पूर्वम् एकादेशः भवति, तत्र कमण्डलु ए भद्रबाहु ए, अनन्तरं तत्र लोपे कृते सति कामण्डलेयः भाद्रबाहेयः इति रूपं निष्पद्यते। फलतः अत्र पूर्वं तत्र एकादेशः भवति अन्तरङ्गतः, अनन्तरं लोपः, तेन एतौ प्रयोगो सिद्ध्यतः। अत्र किञ्चित् आक्षिपति भाष्यकारः, अथ किमर्थम् ईत्वलोपाभ्याम् इत्युच्यते न लोपेत्वाभ्याम् इत्युच्येत। इत्थं भवान् कथं कथयति? इत्वलोपाभ्याम् पुंगापोरेकादेशः ईत्वलोपाभ्याम् इति वार्तिके यत् ईत्वलोपाभ्याम् इत्युक्तं वर्तते, एतत् कथनं कथं वर्तते? लोपेत्वाभ्याम् उच्येत। पूर्वं लोपः पश्चात् ईत्वम् इत्येव स्यात्। लोपेत्वाभ्याम् इति वार्तिके कथनस्य का आवश्यकता इति कश्चन प्रश्नः भवति। एतस्मिन् विषये तत्र कैयटः इति आक्षेपविषये किञ्चित् तस्य व्याख्यानं ददाति। ऊङ्गः ईत्वा सम्भवात् अयं क्रमः अयुक्तः। यतो हि ऊङ्गः पूर्वं लोपेत्वाभ्याम् इत्युच्यते चेत् अत्र काद्रवेयः कामण्डलेयः भाद्रबाहेयः इत्यत्र तु अत्र ईत्वं न भवितुमर्हति, ईत्वम् अयुक्तं वर्तते। अतः ऊङ्गः ईत्वा असम्भवात् अयं क्रमः अयुक्तः। तत्र लोपेत्वाभ्याम् इति क्रमः। यद्यपि अजाद्यन्तम् इति ईत्वशब्दस्य पूर्वनिपातः न्यायः। अजाद्यन्तं यथा यतो हि अत्र ईत्वलोपाभ्याम् ईत्वं च लोपञ्च ईत्वं च लोपश्च इति इत्वलोपे ताभ्याम् इत्वलोपाभ्याम् इत्वलोपौ ताभ्याम् इत्वलोपाभ्याम्। अत्र इतरेतरद्वन्द्व एकस्य पूर्वनिपातः स्यात् इति कथनं वर्तते। तो अजाद्यदन्तम् इति ईत्वशब्दः अजादिः वर्तते, अदन्तोपि वर्तते इति कृत्वा अजाद्यदन्तम् इति सूत्रेण तस्य पूर्वनिपातः भवति। अतः ईत्वलोपाभ्याम् इति वक्तुं शक्यते। तथापि
लक्षणे प्रायेण असौ नात्रीयते अने सूत्र विषये अत्र अजाद्यदन्तम् इति विषयः तत्र प्रायः न श्रीयते इति कृत्वा इत्थं भवितुम् अर्हति। नागेशभट्ट इत्यपि विषये लक्षणे इति विषये कथयति यथा अन्तिकबाढयोर् नेदसाधौ इत्यादि निर्देशैः क्रमानुसारस्य सर्वपूर्वनिपात विधिभ्यः बलवत्व ज्ञापनात् इति कथनं कुर्वन्ति। भाष्यकारः कथयति एतत् कथनं यत् वर्तते संख्यातानुदेशो मा भूति अत्र ईत्वलोपाभ्याम् इति कथनस्य तात्पर्यं वर्तते यथा संख्यमनुदेशानाम् एतस्य अत्र आश्रयणं न भवेत्। यतो हि ऊङ् विषये ईत्वस्य लोप विषये ऊङ् इत्यस्य तत्र एकादेश विषये लोप इत्यस्य प्रयोगः तत्र यथा संगमनदेशानाम् इत्यस्य आश्रयणं न स्यात् इति एतदर्थम् अत्र कृतं। यतो हि ऊङ् विषये ईत्वं भवत्येव नहि। एतदर्थम् अत्र तादृशं स्वरूपम् अत्र कथितम् इति कथनस्य आशयः भाष्यकारस्य। भाष्यकार एवं रीत्या अत्र समाहितं येन अत्र एतस्य आश्रयं न भवेत् इति कृत्वा तादृशं कथनं वर्तते। आपोऽपि एको देशः लोपे प्रयोज्यते। आवोऽपि एकादेशः लोपे प्रयोज्यते यथा चौडिः बालाकिः अत्र भवति। अत्र चूडा इति शब्दः वर्तते। एवमेव बलाका इति शब्दः वर्तते। तो अत्र बलाका इति शब्दात् चूडा इति शब्दः चूडा एवं चूडा इत्यस्य बलाका इति शब्दः अत्र अत इय इत्यनेन सूत्रेण इय चेत् भवति तर्हि आदिवृद्धौ शेत्यां चौडिः इति बालाकिः इति सिद्ध्यति। अत्रापि चूडा इति शब्दः बलाका इति शब्दः अत्रापि चेत् वाक्यसंस्कारपक्षः आश्रितः स्यात् तर्हि चूड शब्दात् बलाक शब्दात् अत्र टापि सति चूड आ बलाक आ अधुना एव तत्र अत इति इय प्रत्ययः भवति। चूड आ इ बलाक अ इ अत्रापि एकादेशोऽपि प्राप्नोति। आपः लोपो प्राप्नोति अकारस्य लोपः अपि प्राप्नोति। किं भवेत् एवं अपि अत्रापि तादृशी स्थितिः भवति। तेन पूर्वं सवर्णदीर्घः भवति अनन्तरं लोपः भवति फलतः चौडी बालाकी इति रूपं सिद्ध्यति। इत्थम् एते प्रयोगाः एवं भूताः अत्र भगवता भाष्यकारेण सम्यक् तेन व्याख्याताः। अनेन ज्ञायते यत् सवर्णदीर्घः अत्र यद्यपि अपवादः तथापि यदा किञ्चित् कार्यमेवं भूतं वर्तते यत् अन्तरङ्गं वर्तते तर्हि तद्भवति अपवादो यत् कुत्रचित् यदा अन्यत्र चरितार्थः भवति तर्हि तस्य अपवादरूपं यद् बलं तद्धीयते। फलतः तत् शास्त्रम् अन्तरङ्गत्वेनापि शास्त्रेण बाधितं भवति सत्यपि अपवादत्वे इति एव रूपेण सम्यक् विचारः भगवता भाष्यकारेण विहितः। यतो हि अग्रे यद् व्याख्यानं वर्तते तत् अधिकं वर्तते अल्पेन समयेन तस्य व्याख्यानं भवितुमर्हति इति कृत्वा अत्र विरम्यते। सर्वेभ्यो नमः। जयतु संस्कृतं जयतु भारतम्।